श्री मानसादेवी अष्टोत्तर शतनामावली। ॐ मानसादेव्यै नमः। ॐ पराशक्त्यै नमः। ॐ महादेव्यै नमः। ॐ कश्यपमानसपुत्रिकायै नमः। ॐ निरन्तरध्याननिष्ठायै नमः। ॐ एकाग्रचित्तायै नमः। ॐ तापस्यै नमः। ॐ श्रीकर्त्यै नमः। ॐ श्रीकृष्णध्याननिरतायै नमः। ॐ श्रीकृष्णसेवितायै नमः। ॐ त्रिलोकपूजितायै नमः। ॐ सर्पमन्त्राधिष्ठात्र्यै नमः। ॐ सर्पदर्पविनाशिन्यै नमः। ॐ सर्पगर्वविमर्दिन्यै नमः। ॐ सर्पदोषनिवारिण्यै नमः। ॐ कालसर्पदोषनिवारिण्यै नमः। ॐ सर्पहत्यादोषहरिण्यै नमः। ॐ सर्पबन्धनविच्छिन्नदोषनिवारिण्यै नमः। ॐ सर्पशापविमोचन्यै नमः। ॐ वल्मीकविच्छिन्नदोषप्रशमन्यै नमः। ॐ शिवध्यानतपोनिष्ठायै नमः। ॐ शिवभक्तपरायणायै नमः। ॐ शिवसाक्षात्कारसङ्कल्पायै नमः। ॐ सिद्धयोगिन्यै नमः। ॐ शिवसाक्षात्कारसिद्धिदायै नमः। ॐ शिवपूजतत्परायै नमः। ॐ ईश्वरसेवितायै नमः। ॐ शङ्कराराध्यदेव्यै नमः। ॐ जरत्कारुप्रियायै नमः। ॐ जरत्कारुपत्न्यै नमः। ॐ जरत्कारुवामाङ्कनिलयायै नमः। ॐ जगदीश्वर्यै नमः। ॐ अस्तिकमात्रे नमः। ॐ तक्षक इन्द्राराध्या देव्यै नमः। ॐ जनमेजय सर्पयागविध्वंसिन्यै नमः। ॐ तक्षक इन्द्रप्राणरक्षिण्यै नमः। ॐ देवेन्द्रादिसेवितायै नमः। ॐ नागलोकप्रवेशिन्यै नमः। ॐ नागलोकरक्षिण्यै नमः। ॐ नागस्वरप्रियायै नमः। ॐ नागेश्वर्यै नमः। ॐ नवनागसेवितायै नमः। ॐ नवनागधारिण्यै नमः। ॐ सर्पकिरीटशोभितायै नमः। ॐ नागयज्ञोपवीतिन्यै नमः। ॐ नागाभरणधारिण्यै नमः। ॐ विश्वमात्रे नमः। ॐ द्वादशविधकालसर्पदोषनिवारिण्यै नमः। ॐ नागमल्लिपुष्पाराध्यायै नमः। ॐ परिमलपुष्पमालिकाधारिण्यै नमः। ॐ जाजीचम्पकमल्लिकाकुसुमप्रियायै नमः। ॐ क्षीराभिषेकप्रियायै नमः। ॐ क्षीरप्रियायै नमः। ॐ क्षीरान्नप्रीतमानसायै नमः। ॐ परमपावन्यै नमः। ॐ पञ्चम्यै नमः। ॐ पञ्चभूतेश्यै नमः। ॐ पञ्चोपचारपूजाप्रियायै नमः। ॐ नागपञ्चमी पूजाफलप्रदायिन्यै नमः। ॐ पञ्चमीतिथिपूजाप्रियायै नमः। ॐ हंसवाहिन्यै नमः। ॐ अभयप्रदायिन्यै नमः। ॐ कमलहस्तायै नमः। ॐ पद्मपीठवासिन्यै नमः। ॐ पद्मामालाधरायै नमः। ॐ पद्मिन्यै नमः। ॐ पद्मनेत्रायै नमः। ॐ मीनाक्ष्यै नमः। ॐ कामाक्ष्यै नमः। ॐ विशालाक्ष्यै नमः। ॐ त्रिनेत्रायै नमः। ॐ ब्रह्मकुण्डक्षेत्रनिवासिन्यै नमः। ॐ ब्रह्मकुण्डक्षेत्रपालिन्यै नमः। ॐ ब्रह्मकुण्डगोदावरीस्नानसन्तुष्टायै नमः। ॐ वल्मीकपूजासन्तुष्टायै नमः। ॐ वल्मीकदेवालयनिवासिन्यै नमः। ॐ भक्ताभीष्टप्रदायिन्यै नमः। ॐ भवबन्धविमोचन्यै नमः। ॐ कुटुम्बकलहनिवारिण्यै नमः। ॐ कुटुम्बसौख्यप्रदायिन्यै नमः। ॐ सम्पूर्णारोग्य आयुष्यप्रदायिन्यै नमः। ॐ बालारिष्टदोषनिवारिण्यै नमः। ॐ सत्सन्तानप्रदायिन्यै नमः। ॐ समस्तदुःखदारिद्र्यकष्टनष्टप्रशमन्यै नमः। ॐ शान्तिहोमप्रियायै नमः। ॐ यज्ञप्रियायै नमः। ॐ नवग्रहदोषप्रशमन्यै नमः। ॐ शान्त्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ शत्रुसंहारिण्यै नमः। ॐ हरिद्राकुङ्कुमार्चनप्रियायै नमः। ॐ अपमृत्युनिवारिण्यै नमः। ॐ मन्त्रयन्त्रतन्त्राराध्यायै नमः। ॐ सुन्दराङ्ग्यै नमः। ॐ ह्रीङ्कारिण्यै नमः। ॐ श्रीं बीजनिलयायै नमः। ॐ क्लीङ्कारबीजसर्वस्वायै नमः। ॐ ऐं बीजशक्त्यै नमः। ॐ योगमायायै नमः। ॐ कुण्डलिन्यै नमः। ॐ षट्चक्रभेदिन्यै नमः। ॐ मोक्षप्रदायिन्यै नमः। ॐ धनुञ्जय गुरुनिलयवासिन्यै नमः। ॐ धनुञ्जय हृदयान्तरङ्गिन्यै नमः। ॐ धनुञ्जय संरक्षिण्यै नमः। ॐ धनुञ्जयाराध्यायै नमः। ॐ धनुञ्जय वैभवकारिण्यै नमः। ॐ सर्वशुभङ्कर्यै नमः। इति श्री मानसादेवी अष्टोत्तर शतनामावलिः।